आचार्याः, सम्माननीयाः शिक्षकाः, कर्मचारिणः, छात्राः, छात्र्यश्च भवन्तः जानन्ति एव यदद्य स्वतन्त्रता दिवसः वर्तते। स्वतन्त्रता दिवसः कथं? यतोहि अस्माकं देशः कदाचित् परतन्त्रः आसीत्। तस्य परतन्त्रस्य स्वतन्त्रः कथं भवेत् एतदर्थम् अस्माकं केचन भारतीयाः नेतारः, परोपकारिणः, साधवः स्वतन्त्रता संग्रामं कृत्वा स्वतन्त्रताम् अस्मभ्यं प्रदत्तवन्तः। तेषां स्वतन्त्रता आंदोलने, स्वतन्त्रता संग्रामे ये प्राणान् त्यक्तवन्तः तेषां कृते अद्य कृतज्ञता ज्ञापनं वयं कुर्मः। कथं परतन्त्रः अस्माकं देशः जातः? तो अत्र स्वार्थः वर्तते मूल कारणं। जनाः स्वार्थिनः यदा अधिकाः भवन्ति तर्हि तु राष्ट्रं परतन्त्रं भविष्यति, गृहमपि परवर्ती भविष्यति। द्विविधः जनः भवति संसारे। एकः तु तादृशः भवति जे खलु अपरस्य कृते जीवन्ति, परोपकाराय जीवन्ति, राष्ट्रस्य विकासाय जीवन्ति, जनानां विकासाय, जनानां उपकाराय जीवन्ति। केचन तादृशाः भवन्ति यत् तत्रैव स्थित्वा स्वोदरं कथं पूर्णं भवेत् तदर्थम् एव यत्नमानाः भवन्ति। तादृशाः एव अधिकाः तस्मिन् समयेपि आसन्। तस्मात् कारणादेव देशः परतन्त्रः जातः। अधुनापि तादृशाः बहवो जनाः वर्तन्ते। तदर्थमेव समस्या आगच्छति। अस्तु, अयं संस्कृत महाविद्यालयः वर्तते। अस्माकं भारतस्य आत्मा अस्ति, कस्यापि राष्ट्रस्य आत्मा भवति कश्चन। तो अस्माकं भारतस्य आत्मा वर्तते। सा आत्मा कस्यांचित् भाषायां निहिता भवति आत्मा। तो भारतीय आत्मा जा वर्तते, भारतीय संस्कृति जा वर्तते, सा एव आत्मा वर्तते। सा संस्कृति संस्कृत भाषायाम् अस्ति। अतएव भारतस्य रक्षा, भारतस्य स्वतन्त्रतायाः रक्षा तदेव भविष्यति यदा संस्कृतस्य सम्यक्तया प्रचारः भविष्यति, संस्कृतेस्य सम्यक्तया प्रचारः भविष्यति। तदर्थम् अधुना केचन नेतारः सन्ति जे प्रयत्नमानाः दृश्यन्ते, परञ्च अत्रापि बहवो तादृशाः जयचन्द्रपदवाच्याः वर्तन्ते जे खलु अधुनापि देशस्य कथम् अहितं भवेत् तदर्थं प्रयत्नमानाः सन्ति। स्वस्य स्वार्थं कथं सिद्धं भवेत्, शिक्षा सम्यक्तया कथं भवेत् तत् वर्तते अस्माकं दायित्वं, तदेव कर्तव्यम्। अस्माकं यद् दायित्वं तदेव यदि भविष्यति सम्यक्तया तर्हि वयं राष्ट्रस्य स्वतन्त्रतायाः रक्षणं कर्तुं समर्थाः भविष्यामः। अन्यथा स्वोदरपूर्णार्थम् एव यदि चिन्त्यमानाः भविष्यामः तर्हि तु अवश्यमेव पुनः देशः परतन्त्रः भविष्यति। तो पुनः अस्माकं देशः परतन्त्रः न भवेत्। तदर्थं वयं सर्वे प्रयत्नं कुर्युः इत्येव वर्तते आशयः स्वतन्त्रता दिवसस्य इत्युक्त्वा अहं विरमामि। अधिकं न समयम्।